नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयमानिलेभ्यः नमोस्तु चन्द्रार्कमरुद्गणेभ्यः जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याकृष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। अद्य अहं सर्वान् नमस्करोमि। मन्येऽहं भवन्तः सर्वे समागताः सन्ति। भवतां सर्वेषां स्वागतम् अहं कुर्वन् प्रकृतम् अहम् अनुसरामि। सर्वे शीघ्रम् आगच्छेयुः इति मदीयाभ्यर्थना। आदौ श्रीमन्तं श्रीरामचन्द्रम् अहं प्रणमामि। भवान् सर्वान् नमस्करोमि। यथाशीघ्रं पुनः अहं शेखरग्रन्थमाश्रित्य तं विस्फोरयितुम् अहम् इदानीं प्रयते। ह्यः कर्तुरीप्सिततमं कर्म इति सूत्रमादाय 25 दिनानि मया शेखरग्रन्थः मया तावत् व्याख्यातः। सूत्रं विशिष्टतमम् आसीत्। सूत्रेऽस्मिन् अनेके विचाराः सन्ति। अतएव महान् कालः अस्माभिः गृहीतः कर्तुरीप्सिततमं कर्मिति सूत्रस्य व्याख्यानाय। तस्मिन्नेव सूत्रे तत्सूत्रान्तर्गतमेव कर्मणि द्वितीया इति सूत्रमासीत्। तत्रापि अन्तर्गतम् अनभिहिते इति सूत्रमासीत्। अतः सूत्रत्रयमाश्रित्य कर्तुरीप्सिततमं कर्म किञ्च कर्मणि द्वितीया किञ्च अनभिहिते इति सूत्रत्रयम् आश्रित्य शेखरग्रन्थः मया तावद् मासं यावत् व्याख्यातः। यदि अस्माभिः सर्वैः ईप्सिततमम् एतत् शब्दजन्य पदार्थः बोधश्च अस्माभिः यदि गृहीतः तर्हि अवश्यं तावद् अग्रिमं सूत्रं सम्यक्तया तावत् अवगतं भविष्यति इति नास्ति कश्चन सन्देहः। कर्मसंज्ञाविधायकानि बहूनि सूत्राणि भवन्ति। तत्र प्रथमं सूत्रं कारकप्रकरणे यदासीत् तत्सम्बन्धिसूत्रं यद्यदासीत् तत्सर्वं मया व्याख्यातम्। इदानीं कर्मसंज्ञाविधायकं द्वितीयं सूत्रं तथायुक्तं चानीप्सितम् इति सूत्रमादाय शेखरकार्येण किम् उक्तं सिद्धान्तकौमुद्यां च किम् उक्तं वर्तते तत्सर्वम् अभिलक्ष्य इदानीं भवतां पुरतः स्वीयं व्याख्यानम् अहम् उपस्थापयामि। तथायुक्तं चानीप्सितम् इति सूत्रं कर्मसंज्ञाविधायकम्। तथायुक्तम् इत्येकं पदं, च इति एकम् अव्ययपदम्, अनीप्सितमिति नय समासघटितं समस्तमिति एकं पदम् इति कृत्वा त्रीणि पदानि अत्र सूत्रे वर्तन्ते। तथा युक्तम् इति एकं पदं, च इति एकं पदम्, अनीप्सितम् इति एकं पदम्। एवं तावत् सम्भूय त्रीणि पदानि अत्र वर्तन्ते। क्रमशः त्रयाणां पदानां व्याख्यानम् अस्माभिः यथाक्रमम् अनुष्ठीयते। तथा युक्तम् इत्यत्र तेन युक्तं तत्प्रकारेण युक्तं तेन प्रकारेण युक्तम् इति तथा युक्तं। तथा युक्तम् इत्यत्र एकं पदमस्ति। च इति यद् अव्ययपदं निपातपदं वर्तते तस्य च इत्यस्य निपातस्य अपि अर्थः अप्यर्थकः चकारः इति आदौ गृहीतव्यः। अप् च इत्यस्य अर्थः अपि, यतोहि निपातानाम् अनेकार्थत्वात् अत्र चकारः अप्यर्थकः अङ्गीकर्तव्यः। अतएव वृत्तौ सिद्धान्तकौमुद्यां सिद्धान्तकौमुदीकारः लिखति ईप्सिततमवत् क्रियया युक्तम् अनीप्सितमपि कारकं कर्मसंज्ञकं भवति इति सिद्धान्तकौमुद्याम् इयं वृत्तिः सिद्धान्तकौमुदीकारेण लिखिता वर्तते।
पुनः तां वृत्तिम् अहं कथयामि भवन्तः सावधानेन शृण्वन्तु। ईप्सित तमवत् क्रियया युक्तम अनीप्सितमपि कारकम कर्म संज्ञकम स्यात्। तर्हि अनीप्सितमपि कारकम इत्यत्र अनीप्सित पदानन्तरम अपि इत्याकारकम निपात पदम वृत्तौ आगतम वर्तते। अनीप्सितम अपि कारकम कर्म संज्ञकम स्यात्। तर्हि अनीप्सितम अपि कारकम इत्यत्र अपि यत् पदम आगतम निपात पदम, तर्हि कस्मात् सूत्रादागतम इति तावत् अवश्यं विचार्यम्। तर्हि अत्रैव सूत्रे तथा युक्तं चानीप्सितम् इत्यस्मिन्नेव सूत्रे चकार पदम अप्यर्थकम निपातानाम अनेकार्थत्वात्, अतः चकारस्य अर्थः अपि एवंच भिन्न क्रमः तथा युक्तं चानीप्सितम् अनीप्सित पदानन्तरं चकारार्थकः चकारस्य यो हि अर्थः अपि तत्पदम अनीप्सित पदानन्तरं योज्यम् अस्मादेव कारणात् अनीप्सितमपि इति इत्याकारकः अर्थः पदद्वयम् आश्रित्य भवति। चकारपदमाश्रित्य अनीप्सित पदमाश्रित्य च अर्थः भवति अनीप्सितमपि। कारके इत्यस्य अधिकारः तम अधिकारमादाय अनीप्सितमपि कारकम्। एवंच कर्तुरीप्सितमं कर्मिति अधिसिंहस्थासां कर्म इत्यानन्तरं तथा कर्तुरीप्सितमं कर्म इति सूत्रात् कर्म पदं गच्छति। तस्मात् अनीप्सितमपि कारकं कर्म संज्ञकं भवति इति चानीप्सितं कारकम् इत्यस्य अर्थः। किन्तु तथा युक्तम् इत्यस्य कः अर्थः इदानीम् अस्माभिः न व्याख्यातं, केवलं चकारस्य व्याख्यानं कृतम्। अनीप्सितं न ईप्सितम् अनीप्सितं, तत्र न ईप्सितम् इत्यत्र ईप्सित पदार्थः कः भवन्तः जानन्त्येव। वारणार्थानाम् ईप्सितः इति सूत्रेपि ईप्सित पदमागतम्। कर्तुरीप्सितमम् इत्यत्र तम रहितं यद् ईप्सित पदं तदेव अत्रापि ईप्सित पदम्। अतः ईप्सित पदस्य विषये भूयसी चर्चा अस्माभिः तत्तत् सूत्र व्याख्यावसरे अस्माभिः कृता। अतः विस्तरभिया इदानीम् ईप्सित पदस्य चर्चा न क्रियते, केवलं समासः अस्माभिः प्रदर्श्यते। न ईप्सितम् इति अनीप्सितं नये समासः। तर्हि न ईप्सितम् अनीप्सितम् इत्यस्य अर्थः ईप्सित भिन्नम्। ईप्सित भिन्नं यत् कारकं तत् ईप्सितम् इच्छोद्देश्यम्। ईप्सितस्य संक्षिप्तः अर्थः इच्छोद्देश्यः। ईप्सितः तद् भिन्नं यत् कारकं तत् कारकमपि कर्म संज्ञकं भवतीति। अनीप्सितमपि कारकं कर्म संज्ञकं भवतीति पदद्वयस्य पदत्रयस्य अधिकृतस्य अधिकृतं यत् पदं तद् तं पदम् आदाय पदत्रयस्य एतावान् अर्थः सम्पद्यते यत् अनीप्सितमपि कारकं कर्म संज्ञकं भवतीति पदत्रयम् आश्रित्य एतावान् अर्थः। किंच तथा युक्तत्वम् इदानीं विचार्यम्। तथा युक्तत्वं किम्? यतोहि अत्र तथा युक्तम् इत्यस्य पदस्य व्याख्यानं सिद्धान्तकौमुदीकारः सिद्धान्तकौमुद्याम् आदौ करोति। ईप्सित तमवत् यः अर्थः आगतः स अर्थः तथा युक्तम् इत्यस्य वर्तते। सिद्धांत कौमुदीकारेण उक्तम् ईप्सित तमवत् क्रियया ईप्सित तमवत् इति यद् आगतं वर्तते तत् केवलं तथा युक्तम् इत्यस्य अर्थः। ईप्सित तमवद् युक्तं, तर्हि तथा इत्यस्य अर्थः तत्प्रकारः तत्सदृशः। यदि तत्सदृशः तथा तेन प्रकारः तथा, अत्र थाल प्रत्ययः प्रकारवचने थाल इति तद्धित प्रत्ययः थाल प्रत्ययः, प्रकारवचने प्रकार इत्यस्य अर्थः सादृश्यम्। अतः प्रकारवचने थाल इत्यस्मात् सूत्रात् तत्शब्देन अत्र थाल प्रत्ययः आगतः। तस्मात् यथा तथा एवं रूपं तावत् सिद्धं भवति। अतः तथा इत्यस्य अर्थः तत्प्रकारः तथा इति, यत् प्रकारः यथा इति। तर्हि एन प्रकारः तेन प्रकारः इति यथा तथा इति रूपं तावत् सिद्धं भवति। यत् तत् शब्दयोः कथा इति किं शब्दात् थाल प्रत्ययः कथा केन प्रकारः कथा इति। तर्हि यदि तथा शब्दस्य अर्थः तत्प्रकारः, प्रकार इत्यस्य अर्थः सदृशः तत्सदृशः, तर्हि तत्सदृशः इत्यत्र तत्पदेन किं ग्राह्यं? तत्पदेन यद् किंचित प्रतियोगिक सादृश्यं भवति, सदृशः यद् किंचित प्रतियोगिकः भवति। यथा चंद्रः इव चंद्र प्रतियोगिकः
सादृश्यः सादृश्यं अंगीक्रियते। चंद्र सदृशः चंद्र प्रतियोगिकः तावत् सदृशः कश्चित् पदार्थः तथैव अत्रापि तत् सदृशः इत्यस्य अर्थः तत् प्रतियोगिकः कश्चित् सादृश्य विशिष्टः पदार्थः। तर्हि तत्पदेन किं गृह्यते? पूर्वसूत्रे कर्तुरीप्सित तमं कर्म इत्यस्मिन् सूत्रे ईप्सित तमं यद् वर्तते तदेव इदानीं पदम् आहोषित तत्पदजन्य पदार्थः अत्र तत्पदेन परामर्श्यते। यतो हि तत्पदं सर्वनाम्नः सत्वात् प्रधान परामर्शित्वात् प्रसिद्धस्य पूर्वस्य पदार्थस्य परामर्शित्वात् पूर्वस्मिन् सूत्रे यत् अस्माभिः ईप्सित तमम् इत्याकारकं यत् पदं तत्सूत्रे वर्तते तदेव तत्सूत्रस्थं पदं तत्पदेन अस्माभिः अत्र परामर्श्यते। येन तत्सदृशः इत्यस्य अर्थः ईप्सित तमवत् सदृशः। ईप्सित तमवत् इति वति प्रत्ययः सादृश्ये आगतः तर्हि तत्पदस्य अर्थः ईप्सित तमं। प्रकारः इत्यस्य विवरणं वति प्रत्ययेन क्रियते तस्मात् ईप्सित तमवत् इति अर्थः तथा इत्यस्य अर्थः ईप्सित तमवत् इति तथा पदार्थः। तदनन्तरं युक्तम् इति ईप्सित तमवत् युक्तं संबद्धम् आप्तुम् इष्यमाणम्। अत्र तथा इत्यस्य यद् विवरणं मया कृतम् ईप्सित तमवत् क्रियया युक्तम् अनीप्सितमपि तर्हि ईप्सित तमवत् इति कथनेन ईप्सित तम भिन्नः ईप्सित तम सदृशः। यतो हि सादृश्यं सर्वथा ऐक्यं न भवति। सादृश्यं यद् किंचित् भिन्नं भवति यद् किंचित् तावत् समानं भवति। अत्र ईप्सित तमवत् यदि उच्यते तथा शब्दस्य अर्थः तर्हि अवश्यं कश्चन एवं भूतः पदार्थः यः ईप्सित तम भिन्नः ईप्सित तम समानः तादृशस्य पदार्थस्य कर्म संज्ञा अनेन सूत्रेण कर्तव्या भवति। सः च कः? ईप्सित तम भिन्नः ईप्सित तम समानः। तर्हि ईप्सित तम भिन्नः ईप्सित तम समानः कश्चित् पदार्थः तर्हि ईप्सित तम भिन्नः ईप्सित तम सदृशः समानः। तर्हि ईप्सित तम सदृशः इत्युक्तौ ईप्सित तमे कीदृशी योग्यता ईप्सित तम पदार्थः कः येन तत् सादृश्यम् इदानीं गृहीतव्यं स्यात्। यतो हि यदि उच्यते चंद्र सदृशं चंद्र भिन्नं चंद्र समानं तर्हि चंद्र भिन्नं चंद्र समानं मुखं यदि वर्तते चंद्र सदृशमपि वर्तते एवं चंद्र भिन्नमपि वर्तते। आह्लादकत्वेन समानं चंद्रत्वेन भिन्नं। चंद्रः चंद्र सदृशः सदृशं मुखम् इत्युक्ते इदं मुखं चंद्र समानम् एवं चंद्र भिन्नं। चंद्रत्वेन भेदः आह्लादकत्वेन समानता। तथैव यदि अत्र उच्यते ईप्सित तमवत् इति ईप्सित तम सदृशः तर्हि ईप्सित तम समानः कश्चित् पदार्थः एवं च ईप्सित तम भिन्नः तद् भिन्नत्वे सति तद्गत भूयो धर्मवत्वं सादृश्यं। तर्हि तद् भिन्नत्वे सति तद्गत भूयो धर्मवत्वं सादृश्यं ईप्सित तमवत् इत्यस्य अर्थः ईप्सित तम प्रतियोगिक कश्चित् सदृशः पदार्थः येन तद् भिन्नः तत्सदृशः तत्समानः गृहीतव्यः। यदि ईप्सित तम भिन्नः ईप्सित तम समानः इत्युक्ते आदौ विज्ञेयम् ईप्सित तम पदार्थः कः तदा वक्तव्यम् ईप्सित तम पदार्थः प्रकृत धातुपात प्रधानीभूत व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यत्वम् ईप्सित तमत्वम्। ईप्सित तमत्वं नाम कः ईप्सित तम पदार्थः पुनः कथयामि प्रकृत धातुपात प्रधानीभूत व्यापार प्रयोज्य प्रकृत धातु फलाश्रयत्वेन इच्छोद्देश्य ईप्सित तम पदार्थः तत्समानः तद्भिन्नः तत्सदृशः कश्चित् गृहीतव्यः। यदि ईप्सित तम
पदार्थ सदृशः ईप्सित पदार्थ यदि अंगीक्रियते, शृण्वन्तु भवन्तः, ईप्सित तम पदार्थ सदृशः कः ईप्सितः, ईप्स तमपरहितः प्रकर्षरहितः। अत्र ईप्सित तम इत्युक्ते प्रकर्षत्वं भासते, ईप्सित इत्युक्ते प्रकर्षराहित्यं भासते। तर्हि प्रकर्षसाहित्येन प्रकर्षसहितत्वेन ईप्सित तमः पदार्थः वर्तते। तर्हि प्रकर्षसाहित्य प्रकर्षराहित्यं, तर्हि किञ्चिदंशे समानः किञ्चिदंशे भेदः। तर्हि प्रकर्षयुक्तत्वेन भेदः, ईप्सितं पदार्थः प्रकर्षयुक्तः, ईप्सितः पदार्थः प्रकर्षरहितः। अतः प्रकर्षराहित्येन भेदः ईप्सितत्वेन, ईप्सित प्रकर्षयुक्ते ईप्सितं पदार्थे ईप्सितः पदार्थः वर्तते। अतः यः ईप्सितं भिन्नः ईप्सित पदार्थः सः ईप्सितं सदृशः, यतो हि तद्भिन्नत्वमपि वर्तते तद्गत धर्मवत्वमपि वर्तते। ईप्सित पदार्थ, ईप्सित पदार्थे केवलं प्रयोज्यत्वं न भासते, ईप्सित तमे प्रयोज्यत्वं भासते। प्रकृत धातुपात्त प्रधानीभूत व्यापार प्रयोज्य प्रकृत धात्वर्थ फलाश्रयत्वम ईप्सित तमत्वम। ईप्सित पदार्थ कहा प्रकृत धातुपात्त प्रधानीभूत व्यापार वाचक, प्रकृत धातुपात्त प्रधानीभूत व्यापार विशिष्ट, व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यत्व। केवलं वैशिष्ट्यमत्र स्ववाचक धातुवाच्यत्व, स्वप्रयोज्यत्वं न भासते ईप्सित पदार्थे। ईप्सितं पदार्थे स्ववाचक धातुवाच्यत्वमपि भासते, स्वप्रयोज्यत्वमपि भासते। अतः ईप्सित पदार्थः प्रकृत धातुपात्त प्रधानीभूत व्यापारवाचक धातुवाच्य प्रकृत धातुवाच्य फलाश्रयत्वेन इच्छोद्देश्यत्वम ईप्सितत्वम, प्रकृत धातुपात्त प्रधानीभूत व्यापार प्रयोज्य प्रकृत धात्वर्थ फलाश्रयत्वेन इच्छोद्देश्यत्वम ईप्सितमत्वम। तर्हि ईप्सितमे पदार्थे प्रकर्षः भासते, ईप्सिते प्रकर्षः न भासते, किंतु तत्र स्ववाचक धातुवाच्यत्वम उभयत्र भासते। अतः किंचिदंशे समानता किंचिदंशे तावद् भेदः। एतावता ईप्सित तम भिन्नः ईप्सितोपि भविष्यति। तर्हि ईप्सितस्य कर्म संज्ञा तथा युक्तम सूत्रेण न स्यात्, अतएव सूत्रे उक्तम अनीप्सितम। अनीप्सितम किमर्थम उच्यते? ईप्सितस्य व्यावृत्त्यर्थम। यद ईप्सित तमवत इत्युक्ते ईप्सित तम भिन्नः यह ईप्सितः ईप्सितम भिन्नः ईप्सितम सदृशः ईप्सितः तस्य कर्म संज्ञा अनेन सूत्रेण न स्यात्। अन्यथा यदि तथा युक्तम सूत्रेण एतेन कर्म संज्ञा स्यात् तदा वारणार्थानाम ईप्सितः इति सूत्रस्य प्रवृत्तिः क्व भविष्यति? यतो हि अग्नेः माळवकं वारयति इत्यत्र अग्निः ईप्सितः माळवकस्तावत् ईप्सिततमः। तर्हि ईप्सिततमस्य कर्म संज्ञा तत् कर्तुरीप्सिततमम् इति सूत्रेण ईप्सितस्य कर्म संज्ञा तथा युक्तम् इति सूत्रेण चेत् स्यात् तदा वारणार्थानाम ईप्सितः इदं सूत्रं पुनः अनवकाशभूतं सूत्रं भविष्यति। अतः तस्य अनवकाशत्वं न स्यात्। अतएव सूत्रे अनीप्सित पदमपि दत्तं वर्तते। अनीप्सित पद इति कथनेन ईप्सित तम सदृशः कः गृहीतव्यः? यः ईप्सित भिन्नः। अतएव अनीप्सितं न ईप्सितम्। ईप्सित तमवत् किं ग्राह्यम्? अनीप्सितं ग्राह्यम्। वन्देहं भवद्भिः सर्वैः अवगतम्। ईप्सितं भिन्नः ईप्सितमत्वं नाम प्रकृत धातु पात्र प्रधानीभूत व्यापार प्रयोज्य प्रकृत धातु फलाश्रयत्वेन इच्छोद्देश्यत्वम् ईप्सितमत्वम्। तत्सदृशः न ईप्सितः अपितु अनीप्सितः कश्चित् पदार्थः गृहीतव्यः। ईप्सितः प्रकृत धातु पात्र प्रधानीभूत व्यापार वाच्य प्रकृत धातु फलाश्रयत्वेन इच्छोद्देश्यत्वम् ईप्सितत्वम्। तादृशस्य ईप्सितत्वस्य ग्रहणं न स्यात् अपितु अनीप्सितस्य ईप्सितरहितस्य ईप्सितं सदृशः ईप्सितरहितस्य ग्रहणं यथा स्यात् तदर्थम् अनीप्सित पदं देयं वर्तते। अतएव अनीप्सितम् इदानीं दत्तम्। तर्हि ईप्सित भिन्नं किमस्ति? यदि विचार्यते श्रीमद्भिः अनीप्सितम् ईप्सितं सदृशं
यदनीप्सितम तत्कारकम कर्म संज्ञकम। यदि ईप्सितम सदृशम अनीप्सितम कारकम कर्म संज्ञम तर्हि अनीप्सितं किम स्थिति? तर्हि अनीप्सितं तावत् द्वेधा अनीप्सितं तावत् द्वौ वर्तेते, द्वेष्यम उदासीनं च। अनीप्सित पदेन तावत् द्वौ पदार्थौ इदानीं वर्तेते, एकः पदार्थः द्वेष्यभूतः, अपरस्तावत् उदासीन पदार्थः। द्वेष्यः न ईप्सितः, अन्यथा द्वेष्यः न स्यात्। द्वेष्यः यस्मिन् पदार्थे प्रीतिः न वर्तते, प्रीति योग्यत्व राहित्य। द्विष अप्रीतौ द्वेष्टुं योग्यः द्वेष्यः, प्रीति योग्य रहितत्वं यस्मिन् पदार्थे न प्रीतिः न वा प्रीतिः एव नास्ति। यथा कश्चित् स्थिति चोरान् पश्यति इति प्रयोगः अस्ति। चोरान् पश्यति, न कश्चित् चोरं प्रति प्रेम करोति। कश्चिदपि जनः प्रेम चोरं प्रति न करोति। अयं चौरः मम प्रियः इति कश्चिदपि नाभ्युपैति। अतः प्रीति योग्यता चौरे न वर्तते, अतएव चौरः द्वेष्यः। यदि द्वेष्यः तर्हि न ईप्सितः अपितु अनीप्सितः। अनीप्सितस्य चौरस्य कर्म संज्ञा पूर्वसूत्रेण न भविष्यति। कथं न भविष्यति पूर्वसूत्रेण? प्रकृत धातु पात्र प्रधानीभूत व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यता चौरे नास्ति। न हि कश्चित् कर्ता एवं इच्छति यद अयं चौरः मदवृत्ति व्यापारजन्य फलाश्रयत्वेन फलाश्रयो भवतु, एतादृशी इच्छोद्देश्यता नास्ति। तस्मात् इच्छोद्देश्यत्वाभावात् कर्तुरीप्सितमं कर्मिति सूत्रेण अनीप्सितस्य द्वेष्यस्य चौर इत्यस्य कर्म संज्ञा पूर्व सूत्रेण न प्राप्ता। अन्येन केनापि सूत्रेण चौरस्य कर्म संज्ञा न प्राप्ता। तस्मात् कथं कर्म संज्ञा कर्तव्या? तस्मात् इदं सूत्रम् आरब्धं तथा युक्तं चानीप्सितम्। ईप्सितमवद भिन्नं यह यत् अनीप्सितम्, ईप्सित भिन्नं यद अनीप्सितं द्वेष्यम उदासीनं तत्सर्वम् अनेन सूत्रेण कर्म संज्ञकं भवतीति। तर्हि इदानीं पुनः ईप्सित तमं विचार्य ईप्सित तमवत् पदार्थम अस्माभिः विचार्यते यदर्थम इदं पदम अस्ति तथा युक्तम। तर्हि अहं कथयामि अत्र अनीप्सितम् इत्यत्र नय पदेन न ईप्सितम् इति नय शब्देन कस्य व्यावृत्तिः, कस्य निषेधः? तर्हि सन प्रत्ययार्थ इच्छायाः एवञ्च ईप्सितमम् इत्यत्र सन प्रत्ययेन आगता या इच्छा तस्याः व्यावृत्तिः नय शब्देन क्रियते। किंच अक्ता प्रत्ययेन यह आगच्छति उद्देश्यभूतः अर्थः तस्यापि अर्थस्य व्यावृत्तिः निषेधः नय शब्देन क्रियते। न ईप्सितम् अनीप्सितम् इत्यत्र न ईप्सित प्रतियोगिक भेदः। तर्हि कस्य निषेधः? ईप्सित भिन्नः। तर्हि ईप्सित भिन्नस्य इत्यत्र नय शब्देन कस्य निषेधः? ईप्सित इत्यत्र प्रतियोगी मुद्रया प्रविष्टस्य सनर्थेच्छायाः अक्ता प्रत्यार्थ उद्देश्यस्य। तर्हि नय शब्देन इच्छा उद्देश्याभ्याम इच्छा उद्देश्ययोः सनर्थेच्छायाः अक्ता प्रत्यार्थ उद्देश्यस्य अनयोः नय शब्देन व्यावृत्तिः। अतः तथा युक्तम् इति शब्देन सनर्थ इच्छा न भासते। एवञ्च अक्ता प्रत्यार्थः यः विषयः उद्देश्यश्च स न भासते। अतः इच्छोद्देश्य पदार्थयोः सनर्थेच्छा अक्ता प्रत्यार्थ उद्देश्य भूतः यः पदार्थः तयोः पदार्थयोः न ईप्सितम् अनीप्सितम् इति नय शब्देन व्यावृत्तिः।
यदि नए शब्देन व्यावृत्ति ही तर्हि सः पदार्थः कः यः नए शब्देन व्यावृत्तो भवति सः कीदृशः पदार्थः स एव पदार्थः तथा युक्तं शब्देन गृहीतव्यः अतएव तथा युक्तत्वं नाम प्रकृत धातुपात प्रधानीभूत व्यापारवाचक धातुवाच्य फलाश्रयत्वं न इच्छोद्देश्यत्वं तथा युक्तत्व पदेन भाषते यतो हि नए शब्देनो द्वयोः व्यावृत्तिः अतएव स्वयमेव ग्रंथकारः नागेशभट्टः मूले शेखरस्य मूलग्रंथे इदानीं तथा युक्तत्वं विचारयति किन्नाम तथा युक्तत्वं तत्सदृशत्वं किम तथा युक्तत्वं नाम ईप्सितमवत् कश्चित् अनीप्सित पदार्थः तर्हि ईप्सितमवत् इत्यत्र सादृश्येन ईप्सिततम प्रतियोगिक सादृश्य विशिष्टः अनीप्सित पदार्थः एव तथा युक्तः तादृशः तथा युक्तः कः तं विचारयितुं शेखर ग्रंथम इदानीं नागेश भट्टः तावद् आरभते तं ग्रंथम अहं पठामि भवन्तः सर्वे शृण्वन्तु। नागेशः कथयति तथा युक्तं तत्त्वञ्च तत्त्वन्नाम तथा युक्तत्वञ्च यतो हि ईप्सितं क्रियया युक्तत्वञ्च तर्हि तथा युक्तत्वं किं समभिभ्याहर्त धात्वर्थ प्रधान व्यापार प्रयोज्य धात्वर्थ फलाश्रयत्वं किम इदानीं नागतम् इच्छा नागता अस्मिन् लक्षणे तथा युक्तत्वस्य लक्षणे उद्देश्यत्वञ्च नागतम् कथं नागतं नए शब्देन निषेधा भवति अनीप्सितम् इत्यत्र नए शब्देन द्वयोः पदार्थयोः व्यावृत्तिः एवञ्च अत्र आगतं समभिभ्याहरत समभिभ्याहरत इत्यस्य अर्थः प्रकृत धातुपात प्रधानीभूत व्यापार प्रयोज्य प्रकृत धात्वर्थ फलाश्रयत्व रूपम तर्हि प्रकृत धातुपात प्रधानीभूत व्यापार जन्य प्रकृत धात्वर्थ फलाश्रयत्वं तथा युक्तत्वं तादृशस्य तथा युक्तत्वस्य इदानीं कर्म संज्ञा अनेन क्रियते यद्यपि ईप्सिते प्रकृत धातुपात प्रधानीभूत व्यापार विशिष्ट फलाश्रयत्वं फलाश्रयत्वेन इच्छोद्देश्यत्वं तत्र ईप्सित पदार्थ केवल प्रयोज्यन भाष प्रयोज्यता न भाषते ईप्सितस्तावत् ईप्सित पदार्थस्तावत् प्रकृत धातुपात प्रधानीभूत व्यापारवाचक धातुवाच्य फलाश्रयत्वम् एवंच ईप्सितमः प्रकृत धातुपात प्रधानीभूत व्यापार प्रयोज्य प्रकृत धात्वर्थ फलाश्रयत्वम् ईप्सितमत्वम् ईप्सितमवद् भिन्नम ईप्सित रहितम ईप्सितम सदृशम ईप्सित भिन्नम यत् तथा युक्तम किम प्रकृत धातुपात प्रधानीभूत व्यापार प्रयोज्य प्रकृत धात्वर्थ फलाश्रयत्वम् तत्र फलाश्रयत्वेन इच्छोद्देश्यता न भासते नहि कश्चित् एवं इच्छति यद अयं चौरः मदवृत्ति व्यापारजन्य फलवान भवतु अतः तत्र इच्छा न भासते एवंच तत्र उद्देश्यता न भासते कर्म प्रत्यार्थ उद्देश्यता न भासते अतः कर्म प्रत्यार्थ उद्देश्यतायाः अक्ता प्रत्यार्थ उद्देश्यतायाः सनर्थ इच्छायाः अत्र व्यावृत्ति तथा युक्तम इति शब्दे भवति अतएव नागेश भट्टेन लिखितं समभिव्याहृत धात्वर्थ प्रधानीभूत व्यापार विशिष्ट प्रकृत धात्वर्थ फलाश्रयत्वम् एव तथा युक्तत्वं तादृशस्य तथा युक्तस्य अनीप्सितस्य च कर्म संज्ञा भवति तत्र कैश्चिद् वैयाकरणैः तथा युक्तं चानीप्सितम् इत्यत्र उदाहरणे ओदनं भुञ्जानः विषं भुङ्क्ते इति द्वेष्यस्य उदाहरणं कश्चिद् वैयाकरणः दत्तवान् द्वेष्यम् एकं तावत् अनीप्सितं भवति उदासीनं च एकं तावत् अनीप्सितं भवति अनीप्सितं द्विविधं द्वेष्यम् उदासीनं च द्वेष्यस्य व्याख्यानं मया कृतं यस्मिन् पदार्थे प्रीति विषयता नास्ति प्रीति विषयता भिन्नत्वं द्वेष्यत्वं तर्हि चौर पदार्थे न कस्यचित् जनस्य प्रीतिः वर्तते तस्मात् द्वेष्यः अतः तादृशस्य द्वेष्यस्य चौरस्य कर्म ओदनं भुञ्जानः विषं भुङ्क्ते इत्यत्र ओदन पदार्थः किं द्वेष्यः आहोषित ईप्सित तमः इति विचारः कर्तव्यः तर्हि
ओदनः इदानीम् ईप्सिततमः वर्तते न तावत् द्वेष्यः। कथं न द्वेष्यः? यतो हि कश्चन रोगादिना कश्चित् जनः पीडितः, रोगादि भयेन मरणम एव श्रेयं मनुते कश्चित् जनः। कस्यचित् जनस्य शरीरे महान् रोगः आगतः, सः इच्छति मरणम एव तावत् श्रेयः वर्तते, मरणम इदानीम् अत्यन्तं श्रेयस्करं, तस्मात् विषं भक्षयति सः। यदि विषं भुङ्क्ते सः तदा तस्य जनस्य मरणासन्नस्य कामस्य जनस्य तावद् यः विषपदार्थः वर्तते सः विषपदार्थस्तावद् ईप्सितम् एव, इच्छोद्देश्यता विषये वर्तते। ओदनं भुञ्जानः भुजिक्रिया फलाश्रयत्वेन इच्छोद्देश्यस्य ओदनस्य यथा कर्म संज्ञा भवति तथैव भुजिक्रिया जन्य फलाश्रयत्वेन इच्छोद्देश्यस्य विषस्यापि कर्म संज्ञा भविष्यति। अतः विषपदार्थोपि तस्य जनस्य कृते ईप्सितः एव वर्तते। यतो हि सः इदानीं मरणम् एव श्रेयस्करं मनुते रोगादिना भयेन, अतएव विषं भुङ्क्ते सः विषं भक्षयति। यदि विषपदार्थः तस्य जनस्य कृते ईप्सिततमः न स्यात् तर्हि कथं सः जनः विषं भुञ्जीत। अतः अवश्यं विषस्तावद् ईप्सिततम पदार्थः, अतः तस्य विषस्य कर्तुरीप्सिततमं कर्मित सूत्रेण कर्म संज्ञा सिद्धा, तदर्थं तथा युक्तं चानिश्चितं सूत्रं नारब्धव्यम्। अतः द्वेष्यस्य उदाहरणं चौरान् पश्यति इत्येव उदाहरणं द्वेष्यस्य देयं। नागेशभट्टः इदानीं लिखति पराधीनतया विषं भुञ्जानि, ओदनं भुञ्जानः विषं भुङ्क्ते इत्यत्र विषं यद्यपि ईप्सितं न अनीप्सितं द्वेष्यं न हि विषं प्रति कस्यचित् जनस्य प्रीतिः, किन्तु इदानीं विषं प्रति अपि प्रीतिः कस्यचित् जनस्य भवति। क्यों? पराधीनत्वेन सः इच्छति स्वकीयं मरणं। यदि स्वकीयं मरणं कामयमानः कश्चित् जनः तर्हि तस्य पुरुषस्य कृते विषं तावद् ईप्सिततमं भवति। अतएव सः विषपदार्थः न तावद् प्रीति अयोग्यः नास्ति, अपिति प्रीतियोग्य एव। अतएव पराधीनत्वेन आत्मानं रोगादिना भयेन वा यदि मरणं तावत् श्रेयस्करं मनुते तदा तस्य कृते विषः प्रीतिविषयः। अतः इच्छोद्देश्यस्य विषस्यापि कर्म संज्ञा पूर्वसूत्रेण सिद्धा, तदर्थं तावद् इदं सूत्रं नारब्धव्यं, द्वेष्यस्य इदम् उदाहरणं नास्ति। अतएव नागेशभट्टः लिखति पराधीनतया विषं भुञ्जानेपि भुजिक्रिया फलाश्रयत्वेन इच्छोद्देश्यत्वात् ईप्सिततमत्वात् पूर्वसूत्रेण सिद्धं विषस्य कर्म संज्ञा। अतएव श्रीमद् भगवान भाष्यकारः अस्मिन् विषये ब्रवीति आतश्च विषम् ईप्सितं यत् तद् भक्षयति। आतः इत्यस्य अर्थः यतः विषम् ईप्सितं अतः तद् भक्षयति। यतः विषम् ईप्सितं वर्तते, यदि विषम् ईप्सितं न स्यात् तर्हि तद् भक्षणं कथं कुर्यात्? अतः विषम् अवश्यम् ईप्सितं, यतो हि पराधीनत्वेन रोगादिना तावत् पराधीनः, राजभयादिना तावत् पराधीनः। अतः राजभयादिना रोगादिभयेन च सर्वथा मरणं श्रेयः मनुते, श्रेयस्करं च मनुते। तस्मात् तस्य जनस्य कृते तावद् विषपदार्थः प्रीतिविषयीभूतत्वेन न द्वेष्यः अपिति अद्वेष्यः। अतः द्वेष्यभिन्नस्य ईप्सितं पदार्थस्य फलाश्रयत्वेन विवक्षितस्य विषस्य कर्म संज्ञा पूर्वसूत्रेण सिद्धा। अतः द्वेष्यस्य उदाहरणं देयं, तस्मात् द्वेष्यस्य उदाहरणं किं? चोरान् पश्यति। इदं द्वेष्यस्य उदाहरणं। किन्नाम द्वेष्यं? विषयेन्द्रिय संबंधात् चौरस्तावद् विषयः इंद्रिय सन्निकर्षः वर्तते। तर्हि इंद्रियाणां विषयैः साकं संबंधात् दृश्यमाना अपि चौराः
न दर्शन योग्याः न कश्चित् जनः चौरम द्रष्टुम इच्छति अयं चौरः मद दृष्टि विषये मद दृष्टौ आगच्छेत् केषाञ्चित् जनानाम् इच्छा न भवति अतः सर्वथा दर्शनोद्देश्या चौरान् पश्यति इत्यत्र दर्शनोद्देश्या न भवन्ति चौराः अतः न प्रीति विषयी विभूताः सर्वथा प्रीति भिन्नाः अतः द्वेष्याः इमे चौराः अतः पूर्वसूत्रेण द्वेष्यस्य चौर पदार्थस्य कर्म संज्ञा न प्राप्ता तदर्थं तथा युक्तं चानिप्सितम् इदं सूत्रम् आरब्धं वर्तते अतः अनेन सूत्रेण अयं चौरः ईप्सित तमवत् इदानीं वर्तते प्रकृत धातुपात प्रधानीभूत व्यापार विशिष्ट फलाश्रयत्वं वर्तते इच्छोद्देश्यता नास्ति अनीप्सित पद सन्निधानात् यतो हि अनीप्सित पदेन तत्र इदानीं सनर्थेच्छायाः उद्देश्यस्य व्यावृत्तिः अतः प्रकृत धातुपात प्रधानीभूत व्यापार विशिष्ट फलाश्रयत्वम् इदमेव तावद् ईप्सितम् तथा युक्तत्वं तर्हि प्रकृत धातुः चोरान् पश्यति दर्श धातुः तद्धातुपात प्रधानीभूत यः व्यापारः दर्शनानुकूल व्यापारः तादृश व्यापारजन्यं यत् फलं दर्शनं तदाश्रयत्वं तावत् चौरे अतः चौरस्य कर्म संज्ञा इदानीं भविष्यति अनीप्सितं कथं वर्तते द्वेष्यत्वात् फलाश्रयत्वं तथा युक्तत्वम् अतः अनेन सूत्रेण कर्म संज्ञा जाता येन चोरान् पश्यति इदम् उदाहरणं सर्वथा अपूर्वम् एतस्य सूत्रस्य वर्तते इति पुनश्च मया उक्तमेव अनीप्सितं द्विविधं भवति द्वेष्यम् उदासीनं च उदासीनं किं यत्र उदासीनं न इच्छा वर्तते जं प्रति न वा द्वेष्यः इच्छा द्वेष्योः भेदः यत्र नेच्छा वर्तते न ईप्सा वर्तते न वा द्वेष्यः वर्तते न तावत् अप्रीतिः यस्मिन् पदार्थे न प्रेम वर्तते न वा इच्छा वर्तते स एव पदार्थः उदासीन पदार्थः अथैव कथयति कश्चित् अहम उदासीनोऽस्मि न यथा भगवान् रामः उदासीनः तावत् जातः वनगमनकाले न तत्र प्रेम आसीत् न तावत् तत्र ईर्ष्या आसीत् न द्वेष तावत् अप्रीतिः आसीत् तर्हि वने ये केचन जनाः भवन्ति स्म तान् प्रति न तावत् प्रीतिः न वा तावत् ईर्ष्या न वा तावत् ईप्सा अतएव न वनं प्रति तावत् प्रीतिः न वा तत्रस्थ्यं वस्तु विशेषं प्रति काचित् प्रीतिः न वा ईप्सा अतएव तत्र औदासीन्य भावं गृहीत्वा ते गतवन्तः एवं भूतः तावत् ईप्सा द्वेषयोः भिन्नः कश्चित् पदार्थः तावत् उदासीनः वर्तते अतएव उदासीन विषये बहु उक्तं गीतायामपि आगतं भवन्तः सर्वे जानन्त्येव तन्न कथयामि अग्रे इदानीं लक्षणं वर्तते उदासीनं च इति उदासीनं मया लक्षणं कृतम् उदासीनस्य ईप्सा इच्छा द्वेषयोः कश्चित् भिन्नः न तत्र इच्छा न वा प्रीतिः यस्मिन् पदार्थे न प्रीतिः न वा इच्छा स एव पदार्थः उदासीनः यथा ग्रामं गच्छन् तृणं स्पृशति ग्रामं गच्छन् इत्यत्र ग्रामं प्रति इच्छा वर्तते गमनेच्छा ग्रामे वर्तते ग्रामं गच्छन् तो ग्रामं गच्छन् इत्यत्र गमनेच्छा कस्यचित् पुरुषस्य गमनेच्छा वर्तते ग्रामे किन्तु तृणे नेच्छा न इच्छा वर्तते तृणे न वा अप्रीतिः वर्तते तृणे न वा द्वेष्यः अयं तृणः न द्वेष्यः न वा इच्छा विषयीभूतः अत्र इच्छा विषयत्वं नास्ति तृणे न वा तावद् द्वेष्यः वर्तते अतः सर्वथा उदासीनः यदि उदासीनः सर्वथा इच्छायाः अनुद्देश्यः अतः इच्छा अनुद्देश्यत्वेन अस्य तृणस्य स्पृश्यमानस्य तृणस्य कर्म संज्ञा पूर्व सूत्रेण न प्राप्ता अतः अनेन सूत्रेण कर्म संज्ञा भवति यथा तस्मात् सिद्धं भवति ग्रामं गच्छन् तृणं स्पृशति एतावता उदाहरणद्वयं द्वेष्यस्य उदाहरणं चोरान् पश्यति उदासीनस्य उदाहरणं ग्रामं गच्छन् तृणं स्पृशति गम्यमानस्य गमनक्रिया विशिष्टस्य गमनक्रिया जन्य व्यापार जन्य फलाश्रयत्वेन संयोगाश्रयत्वेन इच्छोद्देश्यस्य ग्रामस्य यथा कर्म संज्ञा तथैव स्पृश्यमानस्य तृणस्य अनुद्देश्यस्य तृणस्य कर्म संज्ञा उत्तर सूत्रेण अतः ग्रामं गच्छन् तृणं स्पृशति इति वाक्यं कर्म संज्ञकत्वेन तावत् सिद्धं भवति अतएव नागैषः ब्रूते
विषयेन्द्रिय संबंधात दृश्यमानाः अपि एते चौराः न दर्शनोद्देश्याः। यदि दर्शनोद्देश्याः अपि अनिष्ट दर्शनाः, अपि तो एतेषां चौराणां दर्शनम् अनिष्ट दर्शनम्, न इच्छोद्देश्यत्वेन दर्शनं, न कश्चित् एवं इच्छति मदीय दर्शनोद्देश्याः चौराः भवन्तु इति इच्छोद्देश्यता न वर्तते, अनिष्ट दर्शनम एतेषाम्, अतः सर्वथा द्वेष्यः तादृशस्य द्वेष्यस्य कर्म संज्ञा विधानार्थम इदं सूत्रमिति भाष्यकय्यटयोः अस्पष्टम्। एवञ्च तत्र इत्यस्य अर्थः चौरान् पश्यत्यत्र पूर्वेण कर्तुरीप्सितमं कर्मित सूत्रेण सूत्रस्य प्राप्तौ इदं वचनं सर्वं शेखरे आगतम्। अनीप्सितं किमस्ति? अनीप्सितं तावत् द्विविधम्, एकं द्वेष्यम् एकम् उदासीनम्। तर्हि द्वेष्यस्य उदाहरणं दत्तम्, उदासीनस्य उदाहरणं तावत् सिद्धान्तकौमुद्याम्ना दीक्षितस्तावद् वदति, ग्रामं गच्छन् तृणं स्पृशति यथा गंगां स्पृशति इत्यत्र स्पृश्यमानस्य व्यापारजन्य फलाश्रयत्वेन इच्छोद्देश्यस्य गंगादेः कर्म संज्ञा भवति, तथैव स्पृश्यमानस्य व्यापारजन्य फलाश्रयत्वस्य केवलस्य इच्छोद्देश्यत्वाभावात् तृणस्य कर्म संज्ञा न प्राप्ता। वैपरीत्ये तावत् दृष्टान्तं ददाति नागेशभट्टः। यथा स्पृश्यमानस्य गंगादेः, स्पृश्यमानस्य गंगादेः इत्यस्य अर्थः गंगां स्पृशति, गंगां स्पृशति देवदत्तः इत्यत्र देवदत्त व्यापार वृत्ति देवदत्त व्यापारजन्य फलाश्रयत्वेन इच्छोद्देश्यस्य गंगादेः यथा कर्म संज्ञा न तथा तृणं स्पृशति इत्यत्र तृणस्य, यतोहि देवदत्त चैत्रवृत्ति व्यापारजन्य फलाश्रयत्वेन इच्छोद्देश्यता तृणे नास्ति, अतः अनुद्देश्यत्वात् तृणस्य कर्म संज्ञा न प्राप्ता, अतः तद्विधानार्थमिदं सूत्रम्। अतएव वैपरीत्ये दृष्टान्तं दत्त्वा इदानीं समन्वयं करोति नागेशभट्टः। स्पृश्यमानस्य यथा गंगादेः कर्म संज्ञा तथैव तृणादेरपि, अनेन सूत्रेण तृणादेरपि यथा गंगां स्पृशति इत्यत्र स्पृश्यमानस्य गंगादेः पूर्वसूत्रेण कर्मत्वं, तथैव तृणादेरपि अनेन सूत्रेण कर्मत्वम् इति वैपरीत्ये दृष्टान्तम्। अनीप्सित पदाभावी मया पूर्वम् उक्तमासीत्, तथा युक्तम इत्येव सूत्रं कार्यं। किमर्थम् अनीप्सित पदं दीयते? यदि तथा युक्तम इत्येव सूत्रं क्रियते तर्हि तथा युक्तम इत्यस्य अर्थः ईप्सितमवत्, ईप्सितं सदृशः, सादृश्यं तद्भिन्नं तत्समानं भवति। तर्हि तद्भिन्नं तत्सदा समानम्, ईप्सितं भिन्नं ईप्सितं समानं कः भविष्यति? ईप्सितः भविष्यति। तर्हि ईप्सितस्य अग्नेः माळवकं वारयति इत्यस्य ईप्सितस्य अग्नेः कर्मसंज्ञानेन सूत्रेण प्राप्ता भविष्यति। अतः वारणार्थानाम् ईप्सितः इदं सूत्रं सर्वथा निरवकाशभूतम्, अतः निरवकाशत्वेन अपवादभूतं सूत्रं भविष्यति। अपवादत्वेन न कर्तुसूत्रस्य प्रवृत्तिः न वा एतस्य सूत्रस्य, अतः अग्नेः माळवकाद् वारयति इति प्रयोगापत्तिः भविष्यति, सा च आपत्तिः न स्यात्। अतः अनीप्सित पदं देयम्। अनीप्सित पद प्रदानेन ईप्सितं भिन्नस्य, ईप्सितं सदृश, ईप्सितं समानस्य, ईप्सितस्य ग्रहणं न भवति, अपितु अनीप्सितस्य द्वेष्यस्य उदासीनस्य ग्रहणं भवति, न ईप्सितस्य। अन्यथा यदि अनीप्सितं न स्यात् तर्हि ईप्सितं भिन्नं ईप्सितं समानम् ईप्सितस्यापि ग्रहणं स्यात्। अतः अग्नेः माळवकं वारयति तत्र ईप्सितस्य अग्नेः कर्म संज्ञा अनेन सूत्रेण स्यात्। यदि अनेन सूत्रेण सर्वत्र कर्म संज्ञायाः प्राप्ति तदा तत्सूत्रं निरवकाशभूतं स्यात्। किंच यदि तथा युक्तं न दीयते, केवलम् अनीप्सितं कर्म संज्ञकं स्यात् कारकम् इत्येव सूत्रं क्रियते। यदि अनीप्सितम् इत्येव उच्यते तदा विषेण भुङ्क्ते, विषेण ओदनं भुङ्क्ते। विषेण इति करणं वर्तते, करणत्व विवक्षायां तृतीया विषेण। विषेण इत्यत्र अनीप्सितम् इत्येव सूत्रं क्रियते, तथा युक्तं न दीयते। विषेण इत्यत्र यद् विस्पदार्थः सोऽपि अनीप्सितः, न इच्छोद्देश्यः अनुद्देश्यः। अतः अनुद्देश्यस्य विषस्य करणत्वेन विवक्षितस्य पदार्थस्य विषस्य एतेन सूत्रेण कर्मसंज्ञायाः आपत्तिः, सा च विषेण इत्यत्र कर्मसंज्ञा न स्यात्। अतः इदानीं किं दीयते? तथा युक्तं दीयते। यदि तथा युक्तं दीयते तदा विषेण भुङ्क्ते ओदनम् इत्यत्र
करणत्वेन विवक्षितस्य विषस्य इदानीम् अनीप्सितत्वं वर्तते किंतु तथा युक्तत्वं नास्ति यतो हि मया पूर्वमेव उक्तं प्रकृतधातुपात्र व्यापार प्रकृतधातुपात्र प्रधानीभूत व्यापार विशिष्ट फलाश्रयत्वं तथा युक्तत्वं अत्र फलाश्रयत्वं विषये नास्ति अतएव इदं करणं यदि फलाश्रयत्वेन स्यात् तदा कर्म संज्ञा स्यात् अतः करणत्वेन विवक्षितस्य विषयस्य तथा युक्तत्वाभावात् कर्म संज्ञा न भवति अतएव तथा युक्तम् इति पदम् इदानीं दत्तं वर्तते एवञ्च प्रयागात् काशीं गच्छति इत्यत्र यदि तथा युक्तं न स्यात् तर्हि प्रयागात् काशीं गच्छति इत्यत्र काशी तावत् ईप्सितमा वर्तते किन्तु प्रयागस्तावत् अनीप्सितः अनीप्सितस्य प्रयागस्य कर्म संज्ञा इदानीं भविष्यति सा च कर्म संज्ञा न स्यात् तथा तदर्थमेव तथा युक्तं दीयते तथा युक्तत्वं नाम प्रकृत धातु पात्र प्रधानीभूत व्यापार वाचक व्यापार प्रयोज्य प्रकृत धात्वर्थ फलाश्रयत्वं विभागः गच्छति दिगम धातु उपस्थाप्य फलम उपस्थाप्यम फलं नासति अतः विभागाश्रयस्य प्रयागस्य कर्म संज्ञा न स्यात् तदर्थम इदानीं दीयते किं तथा युक्तत्वम् अतएव नागेश भट्टेन उक्तं तत्सत्येतु प्रकृत धात्वर्थ फलाश्रयस्य विभागस्य विभाग रूपस्य फलाश्रयत्वस्य अभावात् न कर्म संज्ञा प्रयागस्य अतएव तथा युक्तं देयम् एतावता नागेश भट्टेन पदकृत्यम् इदानीं विचारितं तथा युक्तम् इत्यस्य पदकृत्यं वर्तते पदस्य प्रयोजनं वर्तते विषेण भुङ्क्ते ओदनम् इति एकं वाक्यं ओ प्रयागात् काशीं गच्छति तत्र प्रयागस्य कर्म संज्ञा न स्यात् अतः तथा युक्तम् अनीप्सितं किम् इदं पदं किमर्थं दीयते अनीप्सितं न दीयते चेत् तदाग्नेः माणवकं वारेति इत्यत्रापि अग्नेः इत्यस्य कर्म संज्ञा स्यात् अतः अनीप्सितमपि पदं देयं तथा युक्तमपि पदं देयं तथा युक्तस्य परिभाषापि अस्माभिः कृता एतत् सर्वम् अल्पीयसाकालेन समग्रं सूत्रं व्याख्यातम् अत्रैव अहं विरमामि किञ्चित् कार्यम् अधिकं वर्तते अतएव रभसा शीघ्रेण मया तावत् सर्वं विवरणं भवतां पुरतः उपस्थापितं श्वः गुरुपूर्णिमा वर्तते गुरुपूर्णिमायां तावदवकाशो भविष्यति अतः मैं गुरुपूर्णिमा के विषय में आप सभी छात्रों को जो मेरे छात्र के रूप में यहाँ हैं जो अध्यापक हैं सुन रहे हों वो तो सभी वंदनीय हैं लेकिन जो छात्र सुन रहे हैं उन सभी को गुरु पूर्णिमा के जो अग्रिम दूसरे दिन आने वाली गुरु पूर्णिमा है जिसका महोत्सव हम लोग प्रतिवर्ष बहुत अच्छी तरह से मनाते थे इस वर्ष गुरु पूर्णिमा जो है चूँकि भारत में बहुत ज़्यादा संक्रमण है इसको देखते हुए हम लोग भगवान से यही प्रार्थना करते हैं सभी लोग सुरक्षित रहें सभी लोग जो है रुग्ण रहित रहें और सभी जो है स्वस्थ रहें और हम सभी को आगे आने वाली गुरु पूर्णिमा के विषय में गुरु पूर्णिमा के शुभ अवसर में मैं सभी को आशीर्वाद प्रदान करता हूं और गुरु पूर्णिमा और उसके दूसरे दिन प्रतिपद तिथि 2 दिन का अवकाश रहेगा गुरु पूर्णिमा को 7 से 8 पाठ नहीं चलेगा और प्रतिपदा को भी 7 से 8 पाठ नहीं चलेगा द्वितीया से हम अकथितंच सूत्र को लेकर के आगे विवेचन करेंगे इन्हीं शब्दों के साथ मैं अपनी वाणी को विराम देता हूं सभी छात्रों को आशीर्वाद प्रदान करता हूं अध्यापकों का वंदन करता हूं वरिष्ठ श्रेष्ठ जो अध्यापक कहीं भी हैं जो इस लाइव में किसी भी रूप में जुड़े हुए हैं उन सभी को मेरा नमस्कार है और छात्रों को मेरा पवित्रतम अवसर में है मैं भगवान विश्वनाथ जी से यही प्रार्थना करता हूं हम